कामपुण्येन कलशेन सुरेश्वर सप्तमेनाभिषिञ्चन्तु क्षयसमुदोजकेतरां वसवस्त्वाभिषिञ्चन्तु कलशेनाष्टमेन तु अष्टमङ्गलसंयुक्ते गोपालनारायणाय नमस्तुते। गङ्गे च यमुनेश्चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेषु सानितो भव कुरुक्षेत्र गया गङ्गा प्रवास पुष्कराणि च एतानि पुण्यतीर्थानि गङ्गोलोकेन समुद्रलोकेन तीर्थोलोकेन पञ्चामृतेन शुद्ध्यजलेन मन्त्रजलेन गोपालनारायणाय स्नानं भविष्यति। श्रेणीपदा विचक्रमे विष्णुगोपावतो धर्माणि धारय ओम बुद्ध महाग्रहाय स्वाहा बुद्ध महाग्रहाय स्याधिप्रत्यधिदैवताय स्वाहा ओम बृहस्पति अति अदर्ज रोहाकृत विभानेषु भूर्भुवस्व बृहस्पति महाग्रहाय स्वाहा बृहस्पति महाग्रहाय स्याधिप्रत्यधिदैवताय स्वाहा। मऊ कहीं तथवा देखने ପଚାରୁଛି। वंगजमेन दत्तः कृतयेन वायु नगेन्द्रियेण प्रथमोदतिष्ठत् गन्धर्वणस्य मगृहणासुरादस्व वसवो निरतिष्ठ शुक्र महाग्रहाय स्वाहा शुक्र महाग्रहाय साधिदैवताय स्वाहा शुक्र महाग्रहाय प्रत्यधिदैवताय वंसन्नदेवीरविष्टय आपो भवन्तु प्रीतये संजोरवि समन्तु न सौरि महाग्रहाय स्वाहा। ओम कांडात कांडा कुर्वन्ति पुरुष सौरि महाग्रहाय साधिप्रत्यधिदैवताय स्वाहा। ओम कांडात कांडा कुर्वन्ति पुरुषं पुरुष स्वरीयेन द्रौपदेन सहस्रेण सत्येन च ओम राहु महाग्रहाय स्वाहा राहु महाग्रहाय साधिप्रत्यधिदैवताय स्वाहा। भूर्भुव କଣ ତୁ ଏ ଭଙ୍ଗାଳ ନେଇକି ଡାକିଲୁ ନା ସେ ଭଙ୍ଗାଳ ନେଇକି ଡାକିଲୁ ନା? ହଁ, କାହିଁ ଭଙ୍ଗାଳ ନେଇ କାହିଁ? 2 ମିନିଟ୍ରେ ଆସିବ। ତୁ କେତେ ମିନିଟ୍ରେ ଆସିବୁ? ଧର ଏଇଠିକି ଆମ ପଡୁକା। ତା ନନା ଡାକୁଛନ୍ତି ତ। ଆଉ ଏଇ ଠାକୁର ପୂଜା ହେଲା ବେଳେ ଠାକୁର ରାଗିବେ। ଆ, ଏଇଠି ବସ, ପୂଜା ହଉଛି ବା, ପୂଜା ସରିଲା, ପୁଷ୍ପାଞ୍ଜଳି ଦେବୁ ଆ। ଚନ୍ଦନ ନାଇବୁ ଆ, ଚନ୍ଦନ ନାଇବୁ ଆ, ଠାକୁରଙ୍କ କତିରେ ଆ। ପୁଷ୍ପାଞ୍ଜଳି ଦେବୁ, ଚନ୍ଦନ ନାଇବୁ, ଆମ ପାଖକୁ ଆ। ଆସ୍ତେ ଯା। ଚନ୍ଦନସ୍ୟ ମହାପୁଣ୍ୟಂ ପବିତ୍ରଂ ପାପନାଶନ ଆପଦା ହରତେ ନିତ୍ୟ ଲକ୍ଷ୍ମୀ ବସତି ସର୍ବ। ଚନ୍ଦନସ୍ୟ ମହାପୁଣ୍ୟଂ ପବିତ୍ରଂ ପାପନାଶନ ଆପଦା ହରତେ ନିତ୍ୟ ଲକ୍ଷ୍ମୀ ବସତି ସର୍ବଦା। ହଉ, ସେ ଗଲା, କ'ଣ କରିବା? ତାକୁ ଅପେକ୍ଷା କରିବା ନା? କହିଲା ଆସିବ, କଣ କହିଲା? ମୁଁ ପଚାରେ ତ। ଗାତ୍ର ଗଚ୍ଛ ସ୍ୱାହା, ସମୁଦ୍ର ଗଚ୍ଛ ସ୍ୱାହା, ଦେବସବିତାର ଗଚ୍ଛ ସ୍ୱାହା, ଗଚ୍ଛ ଗଚ୍ଛ ସୁରଶ୍ରେଷ୍ଠ ସ୍ୱସ୍ଥାनं ପରମ ପଦ ଯଜ୍ଞ ପୁରୁଷ ନାରାୟଣାୟ ସ୍ୱସ୍ଥାନ। कश्यपस्य त्र्यायुषं जमदग्नि त्र्यायुषं जत्यवाना त्र्यायुषं तन्मे वस्तु। ईशान सर्वलोकैकमैशान आयं द्रोणसते श्रियं दशरथे शत्रुक्षयं राघवे मानश्च दिव्यधने गतिश्च भुवने कळं हलधरे अभिशानं दशसहस्रब्राह्मणं सत्यानुभवन्तु सकुटुम्ब सुखी भवन्तु। ননা আমার বড় ভিডিও নিয়ে আমি ନନାକା ପରା ହାତରେ ପକା ଗୋଟେ।